सब मन के जोहार। ये देखे पारत रहो में हमें लक्ष्मी पूजा करे जाती तो यहाँ के किस प्रकार का सजा लहर देखे पारत रहो। तो आज कर पूजा के निहाती सब देखा कर कोशिश कर मन के और इस में यहाँ जी पूजा कर प्रसाद मन बनाते खीरी खीरी स्पेशल बनाते और गोटे पूजा पंडाल है बाकी पूजा नहीं स्टार्ट है तो निहाती रे मन के देखा कर कोशिश करना वीडियो में बने रहो प्रोग्राम। इस टाइप का रहे पंडाल ठो देखे पारत रहो। कुछ देर के बाद में पूजा स्टार्ट है वाला है। संग्रामे संग्रहीतेव सर्वविघ्ननाशनं पूजयामि भगवद् गणेशाय नमः। ह्रीं श्रीं क्लीं मेधा प्रभा जीवन ज्योति शांति क्रांति जागृत शक्ति शक्ति अखंड जगत जननी सिंदूर के बाद में पसंद के साधु देवताय प्रभु नमः स्वस्ति मंत्र नमः स्वस्ति विश्वरूपस्य भागसी पद्मले शिवे सर्वक्षपाणि देवी महालक्ष्मी सरस्वती महाभागे विद्यकमललोचने विश्वरूपे विशालक्षे विद्यादेवी नमस्ते। ओम नमः महालक्ष्मी देवी ओम गायत्री मंत्रिस्य ब्रह्मर्षि गायत्री वरुण गायत्री संगति ब्रह्म मंत्रिस्य वशिष्ठ अर्धज्योतिरंग ब्रह्मा ब्रह्म ज्योतिरंग देवी महादेवी सद्ब्रह्म समाधिष्ठा कोशने विशेषवरदाय सुप्रियाय लंबोदराय जगहिताय नागफणाय जगदीशाय गणपताय नमः। ओम नमः खर्बुष्टलतनु गजेन्द्र भोजनलंबोदरं सुंदर पश्यन्द गन्धलुब्धव्यालम्ब दन्तेश्य विदारिं सरस्वत गणपति सिद्धं प्रथम नमो सुखं पश्य एकदन्तस्य कपिलोक जगर्दक विकट विधायक धूम्रकेतुधादित्य भालचन्द्र गजानन द्वादशानि नामानि च पठे गुणादपे विद्यारम्भे विवाहे च प्रवेशे संग्रामे संकटे चैव सर्वविघ्न विनाशनं ओं गणपताय नमो नमः। विश्वरूपस्य भाग्यसि पद्मलेश्वे सर्वतपारहि देवी महालक्ष्मी नमस्तुते नमस्तुते नमस्तुते। ओम नमः हरं पाप हरं क्लेश हरं शोक हरं शुभं हरं रोग हरं श्रम हरं भारि हर्ये काली काली महाकाली कालिके पापहारिणि धर्मात्महरे देवी नारायणी नमस्ते। महिषन्नि महामाये चामुण्डमुण्डमालिं आयुरोगं भुजं देहि सर्वदेहि नमस्ते। अपराध सहस्राणि क्रियन्ते निशयामया दासिस्य मा भक्त महातो परमेश्वरि गणेशादि पंचदेवताय मा लक्ष्मी देवी नमो नमः। ओम नमः गणेशादि पंचदेवताय प्रभु अनन्तनाथनाथाय शेषाय लक्ष्मीकान्तिहरं शिवशक्तिरूपेण गणेशादि पंचदेवताय नमः। पापहं पापकर्माहं पापतमात्राहि मा पुण्डिकज्ज सर्व पाप हर हरे नमो कमलत्राय हरं प्रनाथाय शेषाय लक्ष्मीकान्ते नमः। गोरगणस्य पंचदेवताय प्रभु हरं शिव शंकराय ओम मा लक्ष्मी देवी नमो नमः। हो जा धीरे धीरे हो। पूर्णिमा मान्दितो मंगलवार वासरं ओम कुंभगोत्रेश्वरं कृष्णासं नाम्नार्थं सपत्नी गौरी सिंह नाम्नार्थं तस्मात् नमः। एतन्मालक्ष्मी दिव्य महापूजा कुर्मार्थं फलं जलं नैवेद्यं धूपं दीपं सिन्दूरं चन्दनं ओम नमः मा लक्ष्मी दिव्यं अर्पणं करुणार्थं सर्वगुणवञ्चा पूर्णार्थं धन धान्यं कृतं सफलं सर्वगुणवञ्चा पूर्णार्थे जय मा लक्ष्मी देवी ब्रह्म पूजा कर्मार्थं ओम नमः मा लक्ष्मी दिव्यं नमो नमः। गोत्र नाम कहूँ नाम गोत्र नाम सीता सिंह नामार्थं नागोत्रेश्वर तस्मात्ं फलं जलं नैवेद्यम् अर्पणं नारिजलम् ओम नमः पुष्पं जलम् अर्पणं कर्मार्थं मा लक्ष्मी दिव्यं नमो नमः। नागोत्रेश्वर चिंतामणि सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यम् अर्पणं करुणार्थं मा लक्ष्मी दिव्यं धूपं दीपं नैवेद्यम् अर्पणार्थं मा लक्ष्मी दिव्यं अर्पणं करुणार्थं नमो नमः। शिव गोत्रेश्वर लक्ष्मी सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यम् अर्पणं करुणार्थं धूपं दीपं अर्पणं करुणार्थं मा लक्ष्मी दिव्यं नमो नमः। नागोत्रेश्वर सुशीला सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यम् अर्पणार्थं धूपं दीपं ओम नमः सिंगारं सहित मा लक्ष्मी दिव्यं नमो नमः। इंद्र गोत्रेश्वर कलावती सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यं धूपं दीपं ओम नमः अर्पणं करणार्थं मा लक्ष्मी दिव्यं सिंगारादि सर्वहं अर्पणं करणार्थं नमो लक्ष्मी दिव्यं नमो नमः। नागोत्रेश्वर शनियार सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यम् अर्पणं करणार्थं धूपं दीपं नैवेद्यं सिंगार सहितं महा लक्ष्मी दिव्यं नमो नमः। कोश गोत्रेश्वर सावित्री सिंह नामार्थं तस्मात्ं फलं जलं नैवेद्यम् अर्पणं करणार्थं मा लक्ष्मी दिव्यं सिंगारादि सर्वः अर्पणं करणार्थं मा लक्ष्मी दिव्यं धन धान्यं कृतं सफलं ओम नमः ओम मा लक्ष्मी दिव्यं नमो नमः। नागोत्रेश्वर सुनीता सिंह नामार्थं ओम फलं जलं नैवेद्यम् अर्पणं करणार्थं सिंगारादि सर्वहं अर्पणार्थे ओम नमः मा लक्ष्मी दिव्यं धूपं दीपं अर्पणं करणार्थं दिग्भंगमं स्वाहं अस्तान्दिवतानमं स्वाहं अस्तान्दिग्भंगमं स्वाहं मातृपितृसेवकमलाय स्वाहं अग्निदेवताय स्वाहं सूर्यदेवाय स्वाहं चंद्रदेवताय स्वाहा वामदेवताय स्वाहं बुधदेवताय स्वाहं बृहस्पतिदेवाय स्वाहं शुक्रदेवताय स्वाहा शनिदेवाय स्वाहा ओम राहुदेवताय स्वाहा केतुदेवताय स्वाहा नवग्रहाय स्वाहा दस्तिपाले स्वाहा अष्टवसिभ्ये स्वाहा गायत्री छंदे स्वाहा अग्निदेवताय स्वाहा ओम धीमहि मा लक्ष्मी दिव्यं स्वाहा मा धीमहि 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 मा लक्ष्मी दिव्यं स्वाहा मा धीमहि मा लक्ष्मी दिव्यं स्वाहा मा धीमहि मा लक्ष्मी दिव्यं स्वाहा ओम धीमहि मा लक्ष्मी दिव्यं स्वाहा मा धीमहि मा लक्ष्मी दिव्यं स्वाहा मा धीमहि मा लक्ष्मी दिव्यं स्वाहा ओम धीमहि मा लक्ष्मी दिव्यं स्वाहा धीमहि मा लक्ष्मी दिव्यं स्वाहा ओम धीमहि मा लक्ष्मी दिव्यं स्वाहा। जय लक्ष्मी माता जय लक्ष्मी। जो कोई न देगा, मियां जो कोई न देगा। ओरे आनंद समाता, ओरे आनंद समाता, पाप उतर जाता। ओम जय लक्ष्मी माता। द्रविणं तमेव तमेव सर्वं मम देव देवं तमेव सर्वं मम देव देवं। यानि कानि पापानि कृतानि पदे पदे। बोलो माँ लक्ष्मी माता की, माँ लक्ष्मी माता की, माँ लक्ष्मी माता की। तो ऑलरेडी हमरा एकर लक्ष्मी पूजा पूजा हो गया। तो निहाती आप देखे पारत रहो। तो एखन आप निकले पड़ी घर बटे पूजा पूजी तो सब खत्म हो चुकल।